श्री गणेशाय नमः। श्रीराम सहस्रनाम स्तोत्रम। श्रीरामाय नमः। अस्य श्रीराम सहस्रनाम स्तोत्र महामंत्रस्य भगवान ईश्वर ऋषिः अनुष्टुप् छन्दः। श्रीरामः परमात्मा देवता श्रीमान् महाविष्णुरिति बीजं गुणभूर्निर्गुणो महानिति शक्तिः संसारतारको राम इति मंत्रः सच्चिदानंद विग्रह इति किलकम् अक्षयः पुरुषः साक्षिति कवचम् अजेयः सर्वभूतानाम् इति अस्त्रं राजीवलोचनः श्रीमान् इति ध्यानं श्रीराम प्रीत्यर्थे दिव्यसहस्रनाम जपे विनियोगः ध्यानं श्रीराघवं दशरात्मजमप्रमेयं सीतां पतिं रघुलान्वयरत्नदीपं राजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि। नीलाम्बुजश्यामलकोमलाङ्गं सीतासमारोपितवामभागं पाणौ महाशायकचारुचापं नमामि रामं रघुवंशनाथं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। ध्यायेदाजानुबाहुं धृतशरधनुषं बद्धपद्मासनस्थं पित्तं वासोवशानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामां कारूढसीता मुखकमलमिललोचनं नीरदाभं नानालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रं नीलाम्भोदरकान्तिकान्तं मनुष्यं वीरासनाध्यासिनं मुद्रां ज्ञानमयीं दधानमपरं हस्ताम्बुजं जानुनीं सीतां पार्श्वगतां सरोरुहगतां विद्युनिभां राघवं पश्यन्ति मुकुटाङ्गदादिविविधकल्पोज्ज्वलाङ्गं भजे। स्तोत्रं राजीवलोचनः श्रीमान् श्रीरामो रघुपुङ्गवः रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः जनार्दनो जितामित्रः परार्थैकप्रयोजनः विश्वामित्रप्रियोदान्तः शत्रुजिच्छत्रुतापनः सर्वज्ञः सर्वदेवादिः शरण्यो वालिमर्दनः ज्ञानभाव्यो परिच्छेद्यो वाग्मी सत्यव्रतः शुचिः ज्ञानगम्यो दृढप्रज्ञः खरध्वंसी प्रतापवान् द्युतिमानात्मवान् वीरो जितक्रोधोरिमर्दनः विश्वरूपो विशालाक्षः प्रभुः परिवृतो दृढः ईशः खङ्गधरः श्रीमान् कौशल्ये योनसूयकः विपुलांसो महोरस्कः परमेष्टिपरायणः सत्यव्रतः सत्यसन्धो गुरुः परमधार्मिकः लोकज्ञो लोकवन्द्यश्च लोकात्मा लोककृत्परः अनादिर्भगवान् सेव्यो जितमायो रघुद्वरः रामो दयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षिः कोदण्डी सर्वज्ञः सर्वकोविदः कविः सुग्रीववरद सर्वपुण्याधिकप्रदः भव्यो जितारिसंवर्गो महोदारो घनाशनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृतागमः अकल्मषचतुर्बाहुः सर्वावासो दुरासदः स्मितभासी निवृत्तात्मा स्मृतिमान् वीर्यवान् प्रभुः धीरोदान्तो घनश्यामः सर्वायुधविशारदः अध्यात्मयोगनिलयः सुमना लक्ष्मणाग्रज सर्वतीर्थमयूसूरः सर्वयज्ञफलप्रदः यज्ञस्वरूपी अग्नेशो जरामरणवर्जितः वर्णाश्रमकरो वर्णि शत्रुजित् पुरुषोत्तमः विभीषणप्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्जेयः पूर्णः पुरपुरञ्जयः प्रमाणभूतो दुर्जेय पूर्णः पुरपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः अभिवन्द्यो महाकायो विश्वकर्मा विशारदः
विनीतात्मा वितरागः तपस्वी शोजनेश्वरः कल्याणप्रकृतिः कल्पः सर्वेश सर्वकामदः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः भ्राजिष्णुः सहनो भोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवबन्धविमोचनः देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धन संसारो तारको रामः सर्वदुःखविमोक्षकृत् विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वकृत् नित्यो नियतकल्याणः सीताशोकविनाशकृत काकुत्सः पुण्डरीकाक्षो विश्वामित्रभयापः मारीच मथनो रामो विराधवधपण्डितः दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः महाधनुर्महाकायो भीमो भीमपराक्रमः तत्त्वस्वरूपी तत्त्वज्ञः तत्त्ववादी सुविक्रमः भूतात्मा भूतकृत्स्वामी कालज्ञानी महापटुः अनिर्वीणो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रशत्रुघ्नः केशवः स्थाणुरीश्वरः भूतादिः शम्भुरादित्यः स्थविष्ठशाश्वतो ध्रुवः कवची कुण्डली चक्री खङ्गी भक्तजनप्रियः अमृत्युर्जन्मरहितः सर्वचित् सर्वगोचरः अनुत्तमो प्रमेयात्मा सर्वादिर्गुणसागरः समः समात्मा समगो जटामुकुटमण्डितः अजेयः सर्वभूतात्मा विश्वक्सेनो महातपाः लोकाध्यक्षो महाबाहुर्मृतो वेद वित्तमः सहिष्णुः सद्गतिः शास्ता विश्वयोनिर्महाद्युतिः अतीन्द्र ऊर्जितः प्रांशुरूपेन्द्रो वामनो बलिः धनुर्वेदो विधाता च ब्रह्मा विष्णु च शङ्करः हंसो मरीचि गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पतिः सर्वदर्पिता सुरमर्दनः जानकी वल्लभः पूज्यः प्रकटः प्रीतिवर्धनः सम्भवोऽतीन्द्रियो वेदो निर्दिशो जाम्बवत् प्रभुः मदनो मथनो व्यापी विश्वरूपो निरञ्जनः नारायणोऽग्रणिः साधुर्जटायु प्रीतिवर्धन नेकरूपो जगन्नाथ सूर्यकार्यहितः स्वभुः नेकरूपो जगन्नाथ सुरकार्यहितः स्वभुः जितक्रोधो जिनारातिः प्लवगाधिपराज्यदः वसुधः सुभुजो नेकमायो भव्यप्रमोदनः चण्डासु सिद्धिदः कल्पः शरणागतवत्सलः अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्रिवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपधृक् वसिष्ठो ग्रामणिः श्रीमान् भानुकूलः प्रियं वदः वसिष्ठो ग्रामणिः श्रीमान् अनुकूलः प्रियं वदः अतुलः सात्विको धीरः सरासनविशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमांस्तादकान्तकः वैकुण्ठः प्राणिनां प्राणः कमठः कमलापतिः गोवर्धनधरो मत्स्यरूपः कारुण्यसागरः कुम्भकर्णप्रभेता च गोपीगोपालसंवृतः मायावी व्यापको व्यापी रेणुकेयवलापः पिनाकमथनो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकचरितो भरताग्रजः श्रीधरः सद्गतिर्लोकसाक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजोधरो धराधारश्चतुर्मूर्तिर्महानिधिः चाणूरमर्दनो दिव्यशान्तो भरतवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गः प्रजागरः लोकगर्भशेषशायी क्षीराब्धिनिलयोन्मलः आत्मयो निरदीनात्मा सहस्राक्षः सहस्रपात् अमृतांशुर्महागर्भो निवृतविषयस्पृहः त्रिकालघ्नो मुनिर्साक्षी विहाय सगतिः कृतिः पर्जन्यः कुमुदो भूतावासः कमललोचनः श्रीवत्सवक्षाः श्रीवासो वीरः लक्ष्मणाग्रजः
लोकाभिरामो लोकारिमर्दनः सेवकप्रियः सनातनतमो मेघश्यामलो राक्षसान्कृत दिव्यायुधधरः श्रीमान् प्रमेयो जितेन्द्रियः भूदेववन्ध्यो जनकप्रियकृत्प्रपितामहः उत्तमः सात्विकः सत्यः सत्यसन्धस्त्रिविक्रमः सुव्रतः सुलभः सूक्ष्मः सुघोषः सुखदः सुधीः दामोदरोच्युतः सारङ्गी वामनो मधुराधिपः देवकीनन्दनः सौरिः सुरः केटभमर्दनः सप्ततालप्रभेता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कविः संवत्सर ऋतुः पक्षो ययनं दिवसो युगः स्तव्यो विविक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधनः सर्वलोकपूज्यो निरामयः रसो रसग्नः सारग्नो लोकसारो रसात्मकः सर्वदुःखातिगो विद्याराशिः परमगोचरः शेषो विशेषो विगत कल्मषो रघुनायकः वर्णश्रेष्ठो वर्णवाह्यो वर्ण्यो वर्ण्यगुणोज्ज्वलः कर्मसाक्ष्यमरश्रेष्ठो देवदेव सुखप्रदः देवाधिदेवो देवर्षिर्देवासुरनमस्कृतः सर्वदेवमयश्चक्री सारङ्गपाणिरघुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषो व्ययः अहल्यापावनः स्वामी पितृभक्तो वरप्रदः न्यायो न्यायिनयी श्रीमान्नयो नगधरो ध्रुवः लक्ष्मीविश्वम्भरा भर्ता देवेन्द्रो बलिमर्दन बाणारिमर्दनो यज्वानुत्तमो मुनिसेवितः देवाग्रणिः शिवध्यान तत्परः परमः परः सामगेयः प्रियो क्रूरः पुण्यकीर्तिः सुलोचनः पुण्यः पुण्याधिकः पूर्वः पूर्णः पूरयिता रविः जटिलः कल्मषध्वान्त ब्रह्मजन्न विभावसुः अव्यक्तलक्षणो व्यक्तो दशास्य द्विपकेशरी कलानिधिः कलानाथो कमलानन्दवर्धनः जयी जितारिः सर्वादिः समनो भवभञ्जनः अलङ्करिष्णुरचलो रोचिष्णुर्विक्रमोत्तमः आसुः शब्दपतिः शब्दागोचरो रञ्जनो रघुः निःशब्दः प्रणवो माली स्थूलः सूक्ष्मो विलक्षणः आत्मयोनिरयोनिश्च सप्तजीवः सहस्रपात् सनातनतमस्तरग्वी विपेशलो जविनाम्बरः शक्तिमान् सङ्घभ्रूनाथ गदापद्मरथाङ्गभृत् निरीहो निर्विकल्पश्च चिद्रूपो वितसाद्वसः सताननः सहस्राक्षः शतमूर्तिर्धनप्रभः हत्पुण्डरीकशयनः कठिनो ध्रुव एव च उग्रो ग्रहप्रतिः श्रीमान् समर्थो नर्थनाशनः अधर्मशत्रुरसो रक्षोघ्नः पुरुहूतपुरुष्टुतः ब्रह्मगर्भो बृहद्धर्मो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् शूललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकुदृषिः नरो नरायण श्यामः कपर्दी नीललोहितः रुद्रः पशुपतिः स्थाणुर्विश्वामित्रो द्विजेश्वरः मातामहो मातरिस्वा विरिञ्चो विष्टरस्रवाः अक्षोभ्यः सर्वभूतानां चण्डः सत्यपराक्रमः वालखिल्यो महाकल्पः कल्पवृक्षः कलाधरः निदाघस्तपनो मोघः श्लक्ष्ण परबलापहृत् कवन्धमथनो दिव्यः कम्बुग्रीव शिवप्रियः शङ्खो नीलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टो तिथिः शूरः प्रमार्थी पापनाशकृत् वसुस्रवाः कव्यवाः प्रतप्तो विश्वभोजनः रामो नीलोत्पलश्यामो ज्ञानस्कन्धो महाद्युतिः पवित्रपादः पापारिर्मणिपूरो नभो गतिः उत्तारणो दुष्कृतिः दुर्गसो दुस्सहो भयः अमृते सोऽमृतवपूर्धर्मी धर्मः कृपाकरः भर्गो विवस्वानादित्यो योगाचार्यो दिवस्पतिः उदारकीर्ति रुद्योगी वाङ्मयः सत्समन्वयः
नक्षत्रमालिनाकेशः स्वादिष्ठानः षडाश्रयः चतुर्वर्गफलो वर्णी शक्तित्रयफलं निधिः निधानगर्भो निर्व्याजो गिरीशो व्यालमर्दनः श्रीवल्लभः शिवारम्भः शान्तिर्भद्रः समञ्जसः भूषयो भूतिकृद्भूतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी महावटुः परार्थवृत्तिरचलो विविक्तः श्रुतिसागरः स्वभावभद्रो मध्यस्थः संसारभयनाशनः वैद्यो वियद्रोक्ता सर्वामरमुनीश्वरः सुरेन्द्रः करणं कर्म कर्मकृत्कर्मदोक्षजः ध्येयो धुर्योधराधीश संकल्प सर्वरीपतिः परमार्थगुरुर्वृद्धः सुचिराश्रितवत्सलः विष्णुर्जिष्णुर्विभुर्वन्ध्यो यज्ञेशो यज्ञपालकः प्रभविष्णुर्ग्रशिष्णुश्च लोकात्मा लोकभावनः केशवः केशिः काव्यः कविः कारणकारणम् कालकर्ता कालशेषो वासुदेव पुरुष्टुतः आदिकर्ता वराहश्च माधवो मधुसूदनः नारायणो नरो हंसो विश्वक्षेणो जनार्दनः विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः वेङ्कुटः पुण्डरीकाक्षः कृष्णः सूर्यसुरार्चितः नारसिंहो महाभीमो वक्रध्वंष्टो नखायुधः आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः गोविन्दो गोपतिर्गोप्ता भूपतिर्भुवनेश्वरः पद्मनाभो ऋषिकेशो धाता दामोदरः प्रभु त्रिविक्रमस्त्रिलोकेशो ब्रह्मेश प्रतिवर्धनः वामनो दृष्टदमनो गोविन्दो गोपवल्लभः भक्तप्रियोच्युतः सत्यः सत्त्वकीर्तिद्युतिस्मृतिः तारुण्यं करुणो व्यासः पापः शान्तिवर्धनः सन्न्यासी शाश्वततत्त्वज्ञो मन्दराद्रिनिकेतनः बदरीनिलयः शान्तस्तपस्वी वेद्युतप्रभः भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः तपोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तिः पुराणग्नः पुण्यदः प्रीतिवर्धनः शङ्खिचक्री गदी सारंगी लांगली मुशली हली किरीटी कुंडली हारी मेखली कवची ध्वजी योद्धा जेता महावीर्यः शत्रुजिच्छत्रुतापनः शास्ता शास्त्रकरः शास्त्रं शङ्करः शङ्करस्तुतः सारथी सात्विकः स्वामी सामवेद प्रियसमः पवनः संहृतः शक्तिः सम्पूर्णाङ्ग समृद्धिमान् स्वर्गदः कामदः श्रीदः कीर्तिदो कीर्तिनासनः मोक्षदः पुण्डरीकाक्षः श्रीराब्धिकृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः सर्वव्यापी जगन्नाथः सर्वलोकमहेश्वरः सर्गस्थित्यन्तकुद्देव सर्वलोकसुखावहः अक्षयः शाश्वतोऽनन्तः क्षयवृद्धिविवर्जितः निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिविनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवा लोहिताक्षो दीप्ताशो मितभाषणः आजानु बाहुसंमुखः सिंहस्कन्धो महाभुजः सत्यवान् गुणसम्पन्नः स्वयं तेजाः सुदीप्तिमान् कालात्मा भगवान् कालः कालचक्रप्रवर्तकः नारायणः परञ्ज्योतिः परमात्मा सनातनः विश्वशृङ्ग विश्वगुप्ता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभावनः सर्वभूतसुहृच्छान्तः सर्वभूतानुकम्पनः सर्वेश्वरेश्वरः सर्वः श्रीमान् श्रितवत्सलः सर्वगः सर्वभूतेशः सर्वभूताशयस्थितः अभ्यन्तरस्थस्तस्मत्सचेता नारायणः परः अनादिनिधनः स्रष्टा प्रजापतिपतिर्हरिः नरसिंहो ऋषिकेशः सर्वात्मा सर्वदुर्गवशी जगतस्थस्तु सश्चैव प्रभुर्नेता सनातनः कर्ता धाता विधाता च सर्वेषां प्रभुरीश्वरः सहस्रमूर्तिर्विश्वात्मा विष्णुर्विश्वदृग्व्ययः
पुराणपुरुषः स्रष्टा सहस्राक्षः सहस्रपात् तत्त्वं नारायणो विष्णुर्वासुदेवः सनातनः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह परं ज्योतिः परं धाम पराकाश परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिवसीश्वरः नित्यः सर्वगतः स्थाणुरुग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृल्लोकभूतविभुः रामः श्रीमान् महाविष्णुर्जिष्णुर्देवहितावहः तत्त्वात्मा तारकं ब्रह्म शाश्वतः सर्वसिद्धिदः अकारवाच्यो भगवान् श्रीगुरुलीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिक सुहृतु सुखी कृपापीयूषजलधिशरण्यः सर्वदेहिनां श्रीमान्नारायणः स्वामी जगतां पतिरीश्वरः श्रीशः शरण्यो भूतानां संसृताभीष्टदायकः अनन्तः श्रीपतिरामो गुणभृन्निर्गुणो महान् इति श्रीरामसहस्रनामस्तोत्रम् अर्पणमस्तु श्रीरामचन्द्र देव की जय।